ओम श्री सूर्यदेवाय नमः। श्री सूर्यकवचम त्रैलोक्यमंगलम नाम श्री गणेशाय नमः। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचम शुभम त्रैलोक्यमंगलम नाम कवचम परमाद्भुतम यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधीपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचम् ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्री सूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्री सूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्य विवर्धनम् कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यमंससि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तौ स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधीपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्री सूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्री सूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्य विवर्धनम् कुष्ठादिरोगशमनं
महाव्याधिविनाशनम् त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु
गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रेयसूर्यश्च प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यमंससि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यश्च प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुगुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रेयसूर्यश्च प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यमंससि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यश्च प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके
तौ स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः हिरिङ्बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यश्च प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यमंससि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुङ्कुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यश्च प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तौ स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः हिरिङ्बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यश्च प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं
त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकं सूर्यो व्यान्नयन् द्वन्द्वमादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः हिरिङ्बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामन्त्र सर्वतन्त्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम्यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रांत्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुबुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकं
सूर्यो व्यान्नयन द्वंद्व मादित्य कर्णयुग्मकम् अष्टाक्षरो महामंत्रः सर्वाभीष्ट फलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामंत्र सर्वतंत्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रेयसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंज्ञं यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचं ऋषिर्ब्रह्मा छन्दो नुष्टुगुहाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन द्वन्द्व मादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्ट फलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामंत्र सर्वतंत्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रेयसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंज्ञं यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब
अज्ञात्वा कवचम दिव्यम यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचम शुभम त्रैलोक्यमंगलम नाम कवचम परमाद्भुतम यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवत् पठानादारणादृष्णो सर्वेषां पालकः सदा एवमिन्द्रादय सर्वे सर्व ऐश्वर्यवाप्नुयुः कवचम ऋषिर्ब्रह्मा छन्दो नुष्टु गुहाहृतः श्री सूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेषु विनियोगः प्रकीर्तितः प्रवणो मे शिरः पातु गृणी मे पातु भालकम् सूर्यो व्यान्नयन् द्वन्द्व मादित्यकर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्ट फलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विशदाढ्यं पातु मे गुह्यदेशकम् अक्षरोक्षो महामंत्र सर्वतंत्रेषु गोपितः शिवो वहिंसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीपदं कान्तिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंयम यः पठे नित्यं रोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्य मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाक्ष यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला न दृष्टुमपि तं क्षमा दुरादेव पलायन्ते तस्य संकीर्तनादपि भुज्रपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्या च विशेषतः धारयेत साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाधिपं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। इति श्री ब्रह्मयामले त्रैलोक्यमंगलम नाम सूर्यकवचम श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।